सर्वेभ्यः प्रणामाः। सर्वेभ्यः स्वागतं च। अद्य अस्माकं सप्तदिनात्मक कार्यशालायाः समापनसत्रमस्ति। अस्मिन् समये अस्माकं प्रार्थनाम् अङ्गीकृत्य समागताः सन्ति आचार्याः मुरलीमाधवन् महोदयाः। एते कालडी विश्वविद्यालये साहित्य विभागस्य निदेशकचराः। साम्प्रतं तिरुवनन्तपुरस्थ कान्दर्लूर् शाला इति शोधसंस्था अस्ति। तत्र एते सन्ति, निदेशकाः सन्ति। अस्माकं सौभाग्यम् इदम्, एते अस्माकं सविधे इदानीं सन्ति इति। वस्तुतः पूर्वमेव एतेषां पार्श्वे निवेदनं तु समर्पितमस्ति। कार्यान्तरवशात् तेषां काठिन्यमासीत्, तथापि अस्माकं आमन्त्रणं प्रार्थनाम् अङ्गीकृत्य एते अङ्गीकृताः समागताश्च। पुनश्च अस्माकं समीपे उपस्थिताः सन्ति आचार्याः प्रोफेसर् PSN राव महोदयाः। यद्यपि एते आधुनिकशास्त्रे आर्किटेक्चर् इति शास्त्रे विद्वांसः, he is an expert and world famous professor in the field of planning and architecture. He is inviting all over the world as an expert in the field of architecture, not only in the modern architecture. He is a scholar of our traditional Vastu Vidya, not only in Vastu Vidya, in Jyotisha also. So we are very lucky that today Professor PSN Rao is also with this August assembly. And of course, पुनः अस्माकं ये प्राचार्य सन्ति सोमेश कुमार मिश्रा महोदयाः, अस्य महाविद्यालयस्य प्रांशुपालः। पुनश्च अस्याः कार्यशालायाः संयोजकाः सन्ति घोषाल महोदयाः, द्विवेदी महोदयाः, सुधाकर महोदयाः। पुनश्च अत्र ये अध्यापकाः सन्ति, अनाध्यापकाः सन्ति। पुनश्च ऑनलाइन माध्यमेन, विश्वजाल माध्यमेन अत्र ये आगताः सन्ति अस्माकं छात्राः, अध्यापक बान्धवाः, अन्याश्च सर्वेषां कृते मम इदं निवेदनमस्ति। भवन्तः सर्वे आगताः, तदर्थं वयमपि धन्याः। सर्वेषां स्वागतं। पुनः कार्यक्रमे आदौ प्रार्थनया शुभारम्भः भवतु। तदर्थम् आह्वयामि डॉक्टर सुधाकर मिश्रा महोदयः। मंगलाचरणं हरिः ओम। सहस्रशीर्षः सहस्राक्षः सहस्रपातः सभूमिभुं सर्वत्र चतुष्षट्टासाङ्गोलां पुरुष एवेदगुं सर्वं जतभूतां जगभाव्यं भूतामृतत्वस्य सानो जदन्ये नातिरोहति जेतावान् महिमातो जाया च पुरुषः पादोषेह भवत् पुनः ततोऽप्यक्वं व्यक्रामस्तासनानसने अभि कर्पूरगौरं करुणावतारम् संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानीं सहितं नमामि गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं सो कविनाशकारकं
नमामि विघ्नेश्वर पाद पंकजम वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। इदानीं भाषणं करिष्यन्ति स्वदेशी रञ्जन घोषाल महोदयः। एते अस्याः कार्यशालायाः नियोजकाः सन्ति, इत्युक्ते संयोजकाः सन्ति। करोति वाचालं पुंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। सर्वशास्त्रमयी गीता, सर्वदेवमयो हरि, सर्वतीर्थमयी गंगा, सर्वदेवमयो मनु। नमः सीतारामदासाय। प्रथमतः श्री श्री सीतारामदास ओंकारनाथ देवानंद श्रीचरण तले तथा अस्य महाविद्यालयस्य प्रतिष्ठात्रीणां प्रोफेसर रमरंजन मुखोपाध्याय महाभागानां श्रीचरण तले हार्दिकं प्रणमामि निवेदयामि। मंचे विराजमानाः नानाशास्त्र निष्णाताः पंडित प्रकाण्डाः प्रवेशादि महाभागाः सम्मुखे समुपविष्टाः अस्य महाविद्यालयस्य हितमुनि परिश्रमाः पंडित प्रकाण्डाः नानाशास्त्रे निष्णाताः अध्यक्ष महाभागाः तथा अस्य महाविद्यालयस्य अध्यापकाः अध्यापिकाः ऑनलाइन माध्यमेन ऑफलाइन माध्यमेन च समवेताः गवेषणरत छात्राः अस्य महाविद्यालयस्य छात्राः संस्कृत प्रेरिताश्च। महदिदं प्रमोद कारणं यत् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपति महाभागानां श्री श्रीनिवास वर्खेडि महाभागानां आर्थिक आनुकूल्येन अस्य महाविद्यालयस्य प्रबंधन समिते अध्यक्ष महाभागानां वेदांत शास्त्र निष्णातानां कर्मयोगिनां प्रोफेसर सुब्रह्मण्य ब्रह्म शर्मा देवानां सुनिर्देशेन अस्य महाविद्यालयस्य हितमुनि परिश्रमाणां आधुनिक चिन्तकारिणां पालिशास्त्र निष्णातानां अध्यक्ष महाभागानां प्रोफेसर सोमेश कुमार मिश्राणां आन्तरिक प्रचेष्टया महाविद्यालयेऽस्मिन् सप्ताहव्यापिनी गीता कर्मशाला अनुष्ठीयते। तस्य शालायाः ये तावत् प्रवचकाः विदग्धाः नानाशास्त्र निष्णाताः दार्शनिक तत्त्वज्ञाः समागताः ते अतीव आनन्ददायिकाः। तेषां स्वकीय भाषणे वर्तमान युवपीढ़ी केचित् विषयाः समुपस्थिताः जान् विषयान् आधारीकृत्य वयं सर्वे अस्माकं सर्वेषां मंगलदायकं भवेत् तथा समाजस्य तथा राष्ट्रस्य उपकारः भविष्यति इति मम विश्वासः। जानन्ति भवन्तः सर्वे जे अस्य अनुष्ठानस्य परिजनार्थं त्रयेन प्रयोजनं विद्यते। एका दक्ष मीमांसादि दर्शन शास्त्र मर्मज्ञ प्रवाचकः, द्वितीयस्तावत् दक्ष सञ्चालकः, तृतीयस्तावत् विदग्ध प्रश्नकर्ताः छात्राः। एषां सर्वेषां सुमेलनेन साहाय्येन सहयोगितया च इदम् अनुष्ठानं साफल्यमण्डितम् अभवत्। तत्र भाषणे काचित् विषयाः समुपस्थिताः। तेषां विषयाणां नामानि यतः मूल्यबोधः, चरित्रं, कर्मयोगस्य किं वैशिष्ट्यं, कथं कर्मयोगस्य उपकारो अस्माकं सर्वेषां भवेत्, कथं समाजस्य कथं राष्ट्रस्य इत्यादि विविधेषु विषयेषु बहवः चर्चा कृताः। तस्मात् कारणात् उपस्थितेभ्यः सर्वेभ्यः स्वागतं सुस्वागतं च
विनिवेद्य मया वाणी विरम्यते। धन्यवाद। इदानीम् अस्य समापनसत्रस्य समापनभाषणं करिष्यन्ति आचार्याः मुरलीमाधवन् महोदयः। वस्तुतः भगवद्गीता भगवतः कृष्णस्य मुखकमलात् आगतम्। कृष्णगीता अस्माकं सौभाग्यवशात् मुरलीमाधवः अत्र आगतः। ततः परं किं सौभाग्यमस्ति? पूर्वम् अस्माभिः श्रुतं साक्षात् भगवतः मुखकमलात्। इदानीम् अस्माभिः श्रूयते माधव मुखकमलात्। एतदेव वैशिष्ट्यं। मुरलीवादकः अस्ति तद् इदानीं स्पष्टं भवति। एतेषां वचनश्रवणात् परं मुरलीवादनस्य यत् सौकुमार्यमस्ति, स्वारस्यमस्ति, अर्थगभीरता अस्ति तत्सर्वं। तस्मात् ये अत्र सम्मिलिताः सन्ति, समवेताः सन्ति, तेषां सर्वेषां पक्षतः अहं एतेषां पुरतः सुस्वागतं पुनरपि व्याहरामि, पुनः सादरं निवेदनं समर्पयामि। भवतां समापनभाषणेन सर्वान् अनुगृह्णन्तु इति। वदने नवनीतगन्धवाहं वचने तस्करचातुरीधुरीणं नयने कुहनाश्रुम् आश्रयेथा चरणे कोमलताण्डवं कुमारम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। पूजनीयाः मम कनिष्ठ सहोदराः अस्य सारस्वत महाविद्यालयस्य अध्यक्ष भरणसमित्याः अध्यक्षभूताः शास्त्रेषु भूरि कृतपरिश्रमाः प्रोफेसर एस सुब्रह्मण्य शर्मा महाभागाः अस्याः कलाशालायाः महापाठशालायाः प्राचार्यत्वेन विराजमानाः प्रोफेसर सोमेश कुमार मिश्रा महाभागाः अत्र आधुनिकेषु एवं प्राचीनेषु अपि बहुषु शास्त्रेषु भूरि कृतपरिश्रमाः प्रोफेसर PSN रावु महोदयाः अस्याः कला शिल्पशालायाः कार्यशालायाः समायोजकाः आदरणीयाः प्रोफेसर घोषाल महोदयाः अन्ये सारस्वत बान्धवाः कर्मचारिणः छात्राः ये अत्र गृहीतारः सन्ति छात्राः प्रयांसः छात्राः सर्वेषां कृते मम प्रणतिः महदिदम् आमोदस्थानं यद् वङ्गदेशे आगत्य विश्रुते श्रीराम वैदिक संस्कृत महाविद्यालये आयोजितेस्मिन् अस्यां कार्यशालायां
किञ्चित् वक्तुम् अवसरो लब्ध इति धन्यमात्मानं मन्ये। महनीयमाहुदस्थानं यद् बहूनां पण्डितानां विशिष्य युवकानाम् अत्र अध्यापकानां तत्र सान्निध्यम् अत्र अस्ति। एतत् सौभाग्यं। वस्तुतः अन्य कार्याधिपातात् अत्र आगतवान्। गीताविषये अत्र समापन सम्मेलने सन्देशरूपेण द्वित्रैः वाक्यैः किञ्चित् प्रस्तोतव्यमिति मम सुहृदा प्रार्थितं। तस्मात् वस्तुतः भगवद्गीतायाः सर्वे जानन्ति कर्ममीमांसा शास्त्रमेतत्। कर्ममीमांसा भवति। कर्मयोगस्य ये व्यावहारिके तले वयं सर्वे व्यावहारिकाः। व्यावहारिकतले प्रपञ्चे प्रायोगिकरीत्या कर्मयोगस्य प्राधान्यं किमिति यत् भगवद्गीतायां वर्णितं प्रतिपादितं वर्तते तत् केरलीयेन एकेन पण्डितेन मेत्तूर् नारायणभट्टपादः इति भूशास्त्रपण्डिताः एते तेषां नारायणीये एकस्मिन्नेव पद्ये समग्र भगवद्गीतायाः आशयः तत्र सङ्गृहीतः। तत्र श्लोकार्थेन न तु पूर्णतया श्लोकपूर्णतया न स्वीकृतं, केवलं श्लोकार्थेन को वध्य कोऽत्र हन्त तदिह वधभियं प्रोज्य मयि अर्पितात्मा सर्वं त्यक्त्वा आचरेयम्। सो भगवता कृष्णेन किमुक्तं? भगवता कृष्णेन उक्तं को वध्यः कोऽत्र हन्त। अत्र वध्यः नास्ति, एवं भेदो नास्ति। तस्मादेव तत्र उक्तं आदौ यद् मया तत्र पद्यमत्र उद्धृतं मया अद्वैतामृतवर्षिणीमिति। अद्वैतामृतवर्षिणी भवति भगवद्गीता। तत्र भेदबुद्धिर्नास्ति। को वध्य कोऽत्र हन्त तदिह वधभियं प्रोज्य मयि अर्पितात्मा। तत्र कर्मकरणे तत्र एतदेव मुख्यं वर्तते, मयि अर्पितात्मा कर्मकरणे। अप कर्मचारणे तत्र एवम् उपदेशः वर्तते, तत्र भगवती सर्वं समर्प्य न्यस्य अनासक्त्या सक्तिं विना अनासक्ति दर्शनं तदेव कर्मयोगः। कर्म यदा कर्मयोगः भवति कर्मयोग रूपेण तस्य उपाख्यानं तस्य वर्णनं अनासक्तियोगेनैव भवति। अनासक्तिं विना कर्मणः कर्मयोग इति प्रतिपादनं नास्ति, अङ्गीकारः नास्ति। वयं सर्वे तत्र कर्म कुर्वन्ति, किन्तु तादृश लौकिककर्म तत्र कर्माणां तादृश व्यवहारः नास्ति, तादृश प्रयोगः नास्ति यद् अयं कर्मयोग इति। कर्मयोग इत्युक्ते योग इति युज्यते इति योगः, युज्यते इति योगः। तस्मात् योगस्य तादृश शास्त्ररूपेण तस्य प्रतिपादनं योगस्य अङ्गीकारः कथं भवेत् इति चेत् तस्य अनासक्तिरेव तत्र। अनासक्तिकृते अनासक्त्या योगनिर्वहणं यदि अस्माभिः क्रियते तत्रापि अनासक्ति कथं भवति? तत्र समग्रे अत्र गीताप्रबन्धे गीताशास्त्रे यदि अस्माभिः दृश्यते तत्र द्रष्टुं शक्यते षड्रिपूणां तत्र दूरीकरणेनैव उपमर्दनेनैव अस्य लाभः भवति। उक्तं काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्यैनमिह वैरिणम्।
तत्र सुस्पष्टतया उक्तं काम क्रोधः एतदेव तत्र मुख्यतया तत्र शत्रुत्वेन न तु अस्माकं पाकिस्तान् शत्रुत्वेन नयाति चैना नयाति तत्र तादृश शत्रुत्वमनोभावः नास्ति शत्रुः वस्तुतया अस्माकम् अन्तरे भवति अन्तर्भागे भवति मनसि वर्तते तादृश कामात् भवति सम्मोहः सम्मोहात् स्मृतिभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति इति क्रमिकतया शास्त्ररीत्या कथं कामः भवति काम अभावे काम प्राप्त्यर्थं कथं क्रियते तत्र कामस्य प्राप्तेः अभावे कीदृशी भवति तस्य क्रोधः कथं सम्भाव्यते क्रोधः कथं द्वेषरूपेण कथं तस्य क्रोधस्य पुनः कथं तस्य विकासः भवति इत्यादि विषयेषु तत्र क्रमशः तत्र प्रतिपादनमस्ति शास्त्रीयरीत्या तत्र सामाजिकदृष्ट्या अस्माकं मानसिक मनःशास्त्रदृष्ट्या बहुषु तत्र प्रकारेषु एतादृशानां विषयाणां तत्र सूक्ष्मतया पठनीयं सूक्ष्मेक्षिकया पठनं करणीयमिति एतादृश विषयाणां सर्वेषामपि अत्र वस्तुतः मया चिन्त्यते अस्यां कार्यशालायां प्रोफेसर् कौशल महाभागानां तत्र निर्देशने एतत् सर्वं सम्भूतमिति मन्ये तत्र दिनसप्तकं व्याप्य अस्याः कार्यशालायाः तत्र प्रवृत्तिः सञ्जाता महान् सन्तोषः एतैः वाक्यैः मया तत्र विरम्यते मया इतोप्यधिकं ऊर्ध्वमपि तत्र एतादृशाः कार्यशालाः अत्र आयोजनीयाः सन्ति I propose to the chairman and also the principal both are very dynamic two administrators here and the teachers also they are very cooperative and academic by mind so I request them that tesham सहयोगेन मार्गदर्शने एतादृश कार्यक्रमाणां तत्र तादृशं सारस्वतं वातावरणम् अत्र निर्मातव्यं भवद्भिः गौरवबुद्ध्या इत्युक्त्वा विरमत्ययं जनः नमस्कारः एषः महाभागानां गुरुगम्भीरभाषणेन वयं सर्वे उपकृताः तथा अस्य महाविद्यालयस्य वैभवमपि वर्धितं जातम् अधुना अस्य महाविद्यालयस्य अस्य प्रबन्धसमितेः सभापति महाभागाः अत्र विराजन्ते प्रोफेसर सुब्रह्मण्य शर्मा देवानन्द अत्र देवानन्द सुललित भाषणं श्रोतुं वयं सर्वेषाम् इच्छामः तर्हि भवन्तु भवन्तः भवतां सख्यं भाषणम् उत्थापयन्तु तत्र मम सान्निध्यं वस्तुतः कार्यान्तरवशात् एते अत्र आगताः सपदि अस्माभिः निवेदनं समर्पितं तैरङ्गीकृतं मुख्यभाषणम् अस्माभिः श्रुतं च अस्माकम् अस्य कार्यशालायाः चयनसन्दर्भे तत्र यस्मिन् विषये तत्र कार्यशाला करणीया इति चिन्तनावसरे अस्माभिः अयं विषयः चितः भगवद्गीतायां योगदर्शनं तस्य समाजोपयोगिता च वस्तुतः कर्मयोगः इदानीमेव मुरलीमाधवन् महोदय द्वारा कथितं कः वध्यः वथनं कः करोति वस्तुतः वेदान्त चिन्तायाम् एतादृश वधो वा हननं वा किमपि नास्ति अवध्यः किन्तु अत्र विषयः कः अद्वैत वेदान्तः अस्ति चेदपि कर्मयोगः कर्मयोगे यदा चिन्तनं भवति तत्रैव उक्तं
किं कर्म किम अकर्मेति कवयोप्यत्र मोहिताः। कः कविः? कविः त्रिकालज्ञः कवि, ऋषि अस्ति। ऋषयः क्षीणकल्मषः। तादृग्विधाः अपि जनाः विमोहं गताः, तेषामपि किं कर्म किम् अकर्मेति ज्ञानं नास्ति। तर्हि अस्मादृशानां का अवस्था? गहना कर्मणो गतिः इत्यपि अस्ति। गहनो कर्मणो गतिः। तर्हि कर्मविषये कुत्र निश्चयः, कथं निश्चयः? वस्तुतः अत्र किं जातं? भगवद्गीतायां प्रथमोऽध्यायः अर्जुनविषादयोगः। कुत्र विषादः? रणाङ्गणे विषादः। सर्वं श्रुत्वा ज्ञात्वा अधीत्य अर्जुनः आगतवान् रणाङ्गणं प्रति। किमर्थं? सः ज्ञानी अस्ति, सम्पूर्णमपि ज्ञानं विद्यते तत्र, तथापि समये आगते सः विषादग्रस्तः। अस्माकं समाजे अपि अवस्था सा एव अवस्था। तर्हि तस्मिन् समये तम् उपदेष्टुं कः योग्यः? भगवन्तं विहाय अन्य कोऽपि नास्ति। तस्मात् भगवता आदौ ज्ञानं तत्र तेषां पुरतः स्थापितं। तदेव सांख्ययोगः। सः तस्य यत् अज्ञानमासीत् अज्ञानस्य दूरीकरणं जातं, तदनन्तरमेव कर्मयोगस्य प्रस्तावः। किमर्थं? सः उत्तमः मनुष्यः स्यात्। एकमहम् इदानीं स्मरामि, बहवः ये सन्ति सर्वे संस्कृतभाषायां व्युत्पन्ना वा तदा स्यात्। सुवर्णस्य परीक्षणं कथं भवति? सुवर्णमस्ति, सोने का जो टेस्टिंग होते हैं ना, वो कैसे करेंगे? 4 प्रकार से होते हैं। सुवर्णस्य परीक्षणं चतुर्था भवति। सोने का जो टेस्टिंग है ना, 4 प्रकार से होते हैं। इसका जो क्वालिटी है, हाउ वी कैन टेस्ट द क्वालिटी ऑफ गोल्ड, 4 टाइप्स ऑफ टेस्टिंग होते हैं। चतुर्था भवति। जो सोने का जो है, आप सोने का जो दुकान में जाते हैं तो वो लोग अपना पुराना सोना भेजना चाहते तो वहां जाएंगे। वो लोग क्या करेंगे? पहले स्टोन में ऐसा निखर्षणा, पहले निखर्षण होते हैं। और दूसरा छेदना, वो जो आपके पास जो स्वर्ण का जो होते हैं ना, जो माला हो, अंगुली हो, वो कटिंग करते हैं। कटिंग करके देखते हैं इसमें क्या है। सुवर्ण, निखर्षण, छेदन, तापताड़नैः। इसके बाद क्या करेंगे? तापनम, तापनम करोति। हाँ, अग्नौ स्थापयति। अग्नेः किं वैशिष्ट्यमस्ति? तत्र यदि यत् मालिन्यमस्ति सर्वं नाशयति। जो सोने का जो है ना, जो अग्नि में डाल देते हैं, इसके बाद प्यूरिफाई होते हैं। और लास्ट है ताड़नैः, ताड़नं करोति। जो स्वर्ण का जो है ना, वो हमके पास है, वो जो ब्लैक स्मिथ होते हैं, गोल्ड स्मिथ होते हैं, वो कैसे करते हैं? ऐसा ताड़न करके जो बनाते हैं। इस तरफ सोने का जो टेस्टिंग है 4 प्रकार होते हैं। जो उत्तम मनुष्य को भी कैसे टेस्टिंग करेंगे? कः उत्तमः? इदानीं तत्र अर्जुनः उत्तमः मनुष्यः जातः, वस्तुतः ज्ञानी अस्ति, तथापि समये आगते सः असमर्थः जातः। अत्रैव उच्यते उत्तमस्य पुरुषस्य चयनं निर्णयः कथं भवति? आदौ वदति त्यागेन। किम् आवश्यकं? त्यागः। त्यागः इत्युक्ते किमस्ति? रिनंसिएशन। हिंदी में क्या बोलेंगे? त्याग करना है। ये त्याग इतना इजी है क्या? देखिए, अपना मन में देखिए, ये तो हमारा जो गुरुजी है, द्रोण गुरुजी है, जो सामने है वो भीष्म पितामह है,
उन लोगों को हम ये हत्या कैसे करेंगे? बाकी कुछ है तो भी कोई दिक्कत नहीं, उनको हत्या हम करेंगे। वो पाकिस्तान से आ गया, नहीं तो इधर से आ गया, वो हत्या करने में कोई दिक्कत नहीं। गुरुजी है इसलिए गुरुजी को हत्या कैसे करेंगे? हैं? ऐसा भाव भेद आ गया ना। ये भेद को क्या करना है? हाँ, त्यागे न। त्याग के लिए क्या चाहिए? त्यागम त्यागस्य कृते किम आवश्यकम? ज्ञानस्य आवश्यकता अस्ति। तर्हि आदौ त्यागः, तदनन्तरं ज्ञानः, तदनन्तरं शीलः अपेक्षितः। ज्ञानात् परं किम् आवश्यकं? किम् आगच्छति? उत्तमज्ञानी अस्ति चेत् तस्य स्वभाववैशिष्ट्यं भवेत्। अन्तिमम् अस्ति कर्मण। पश्यन्तु क्रमः कथं तत्र निर्दिष्टमस्ति। इदं अस्मिन् वाक्ये श्लोके श्लोकमस्ति, श्लोके एवं क्रमः निर्दिष्टः। आदौ त्यागः, तदनन्तरं तदेव इदानीम् आचार्यमुखादपि निर्गतमस्ति। भगवद्गीतायाः प्रसिद्धं व्याख्यानमस्ति अनासक्तियोगः इति। महात्मा गान्धिना तदेव उक्तम्, अनासक्तियोगं तदेव। मयापि चिन्तितं समयाभावात् अनासक्तियोगः इति। आसक्ति कथं न भवति? त्यागः आवश्यकः। Our independence struggle mainly is based on anasakti yoga led by Mahatma Gandhi. तदेव भगवद्गीता बारंबार अहम उच्चारण करोमि गीता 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 त्याग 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 इति। तर्हि किम् आवश्यकम्? अनेन क्रमेण उत्तमः पुरुषः भवति। गीतायाः प्रस्तावात् परं उत्तमः जातः, अहं मम इति भावः नष्टः। तदनन्तरं सर्वं जातं। भारतम् इदानीं भारतत्वेन आगतं सिद्धमस्ति। तादृशगीता अस्माकं पुरतः अस्ति। इदं तु शास्त्रं सर्वत्र महाविद्यालयेषु विश्वविद्यालयेषु IIT वा IIM वा अस्माकं स्कूल ऑफ प्लानिंग वा सर्वत्र तत्र पाठ्यपद्धतौ भगवद्गीतायाः अवश्यं स्थानं देयं, प्रवेशः करणीयः। इदं तु स्पष्टं जातम्। अत्र विदेशेषु स्वदेशे ये विद्यमानाः संस्कृतप्रियाः अनुरागिणः शास्त्रप्रियाः ऑनलाइन माध्यमेन आगताः। अहं चिन्तयामि सर्वे अनेन लाभान्विताः इति। पुनश्च अस्य आयोजने अधिकम् अहं तत्र चर्चां इदानीं न करोमि। वस्तुतः बहु वक्तव्यमस्ति, समयाभावात् एकमेव वक्तव्यमस्ति। पुनरपि एतादृशरीत्या अस्माभिः कार्यशालायाः आयोजनम् अत्र क्रियते, अनुष्ठीयते। तदानीमपि भवन्तः सर्वे ऑनलाइन माध्यमेन वा ऑफलाइन माध्यमेन वा साक्षात् वा आगत्य अत्र भागं गृह्णीयात्। तदर्थम् इदानीमपि आह्वानमस्ति। पुनश्च यत्र यत्र संशयः अस्ति तद् अत्रापि प्रेषयितुं शक्यते। ये विशेषज्ञाः आगताः, विभिन्नः देशेभ्यः आगताः, ते सर्वे इदानीं कृतज्ञता अर्हाः। तेषां सर्वेषां कृते अस्मिन् क्षणे अहम् अस्माकम् आधमर्ण्यमपि विनिवेदयामि। पुनश्च अत्र वर्खेडी महोदयः, अस्माकं कुलपति महोदयः, तेषामेव अनुकम्पया अयं कार्यक्रमः अत्र सुसम्पन्नः जातः। तेषां कृते अस्माकं पक्षतः सविनयम् अस्माकम् आधमर्ण्यं कार्तज्ञं विनिवेदयामि। पुनश्च तत्र मुरली कृष्णमहोदयाः सन्ति, मधुकेश्वर भट्ट महोदयाः सन्ति। तेषां सर्वेषां कृते अस्माकं पक्षतः आधमर्ण्यं अध्यक्षस्य सकाशात् स्थित्वा पुरतः इत्युक्ते स्थाने स्थित्वा मम आधमर्ण्यं विनिवेदयामि। पुनरपि मिलामः। अस्य सार्थकता जाता इति चिन्तयित्वा विरमत्ययं जनः। बहुत बधाई देता हूँ आपको। उधर धन्यवाद भाषणं प्रदर्शन्ति। अस्य महाविद्यालयस्य परिश्रमाः संगोपनको विशेषज्ञाः वेदान्त विभागीयाः अध्यापकाः डॉक्टर द्विवेदी महाभागाः उपस्थापयन्ति। अद्य सप्ताहव्यापिनी राष्ट्रीय कार्यशालायाः समापन सत्रं प्रचलति।
अत्र समुपस्थिताः सम्मान्याः नानाविधशास्त्रेषु विशारदाः अस्माकं महाविद्यालयस्य विद्यालय अध्यक्षपदम् अलङ्कुर्वाणाः प्रोफेसर सुब्रह्मण्य शर्मा महाभागाः जेषां जे सर्वदा महाविद्यालयस्य विकासाय अस्मान् मार्गं निर्दिशन्ति उत्साहयन्ति अतः तेभ्यः हार्दं कार्तज्ञं निवेदयामि। अस्याः कार्यशालायां समुपस्थिताः स्वकीयं व्यस्तताम् अपरिगणय्य अत्र वैदिश्वपूर्ण व्याख्यानेन अस्मान् अनुगृहीतवन्तः। अस्याः कार्यशालायाः मुख्यातिथयः सम्मान्यः प्रोफेसर मुरली महाभागाः तेभ्यः अहं आगमनीयं विनिवेदयामि। अत्र अस्माकं मध्ये उपस्थिताः आसन् प्रोफेसर राव महाभागाः येषाम् उपस्थितिः अस्माकं कृते गौरवास्पदः उत्साहवर्धकः आसन्। अतः अहं भूयो भूयः धन्यवादान् प्रकटयामि। अस्मात् अत्यंत कारुणिकाः परम कारुणिकाः अस्माकं महाविद्यालयस्य प्राचार्य महाभागाः जेषां शास्त्र संरक्षणाय संस्कृत संवर्धनाय महाविद्यालयस्य विकासाय च यत्किमपि कर्तुं सन्नद्धाः भवन्ति। अतः तेभ्यः तेषां चरणकमलेषु प्रणामाञ्जलिं निवेदयामि। अत्र अत्यंत विकटे समये अस्याः कार्यशालायाः सम्पूर्णं दायित्वं स्वीकृत्य असफलतया सम्पादितवन्तः। अस्माकं महाविद्यालयस्य धर्मशास्त्र विभागस्य अध्यक्षपादाः शास्त्रेषु कृतभूरि परिश्रमः डॉक्टर सुदेश गोसाल महाभागाः तेभ्यः अहं कार्तज्ञं निवेदयामि। अस्य कार्यशालायां ये विशिष्ट वक्तारः आसन् जे स्वकीय वैदुष्यपूर्ण व्याख्यानेन अस्मान् उपकृतवन्तः तेभ्यः सर्वेभ्यः अहं भूयो भूयो कार्तज्ञं निवेदयामि। अस्याः कार्यशालायां ये ऑनलाइन माध्यमेन अतिथयः छात्राः विद्वांसः उपस्थिताः सन्ति तेभ्यः सर्वेभ्यः अहं कार्तज्ञं समर्पयामि। अस्याः कार्यशालायाः कृते अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य यशस्विनः कुलपतयः कुलसचिवाः जे अस्याः कार्यशालायाः कृते धनस्य साहाय्यं कृतवन्तः ते धन्यवादे विभूष्यन्ते। अन्ते अस्माकं महाविद्यालयस्य अध्यापकाः कर्मचारिणः जे अस्याः कार्यशालायाः कृते साहाय्यं कृतवन्तः तेभ्यः सर्वेभ्यः अहं हार्दिकं कार्तज्ञं निवेदयामि। येषां परोक्षापरोक्षरूपेण साहाय्यं प्राप्तं तेभ्यः सर्वेभ्यः कार्तज्ञं विनिवेद्य भूयो भूयो धन्यवादान् प्रकटय्य वितीर्य अहं विरमामि नमामि। अस्तु सर्वं शुभं जातं सर्वेभ्यः पुनरेकवारं अस्माकं पक्षतः धन्यवादाः पुनर्दर्शनाय। हरि ओम्। शान्तिमन्त्रेण समापयामः। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः पश्यन्तु मा कश्चित् शान्ति शान्ति शान्ति।
ऐसा तो यहाँ अरेंज करते हैं यहाँ